नमः सर्वेभ्यः। अद्य दशगणी प्रक्रियायां 12 पाठः। अद्य वयं लोट् लकारे अङ्गकार्याणि अङ्गस्य प्रत्ययस्य च योजनं कथं भवति इति पश्यामः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। मुनित्रयं नमस्कृत्य तरुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। लोट्लकारे प्रत्ययनिर्माणे लाधिकारे एतानि सूत्राणि क्रमशः उपयुज्यन्ते। लोटो लङ्वत् एरुः सेर्ह्यपिच्च मेर्निः आमेतः सवाभ्यां वामौ आडुत्तमस्य पिच्च एत ऐ इति। तत्र परस्मैपदप्रत्ययान् पश्यामः चेत् तत्र एतेषां सूत्राणां प्रयोगः भवति। तत्र ति I think I forgot to include one more sutra. So झोन्तः अदभ्यस्तात् इत्यनेन अन्ति अति, यदि अभ्यस्तमङ्गम् अस्ति तर्हि अति, सामान्यम् अङ्गं चेत् अन्ति आदेशः। ततः लोटो लङ्वत् इत्यनेन लोट्लकारस्य लङ्वत् अतिदेशः क्रियते। तेन अतिदेशेन सूत्रद्वयस्य प्रयोगः अस्माभिः क्रियते। नित्यं ङितः इत्यनेन वस्मसोः अकारस्य लोपः क्रियते। तस्थस्थमिपां तान्तन्तामः इत्यनेन तां तं त इति त्रयः आदेशाः क्रियन्ते। ततः एरुः यत्र यत्र इकारः भवति तत्र उकारादेशः। सो ति इत्यत्र इकारस्य तु, अन्ति अन्तु, अति अतु, एतेषु एरुः इत्यस्य प्रसक्तिः। सेर्ह्यपिच्च सि इत्यस्य हि इति आदेशः भवति, स च अपित् भवति इति सूत्रेण उच्यते। तस्य हेः हुजल्भ्यो हेर्धिः इत्यनेन हु धातोः अङ्गम् अस्ति चेत् अथवा झलन्तम् अङ्गम् अस्ति चेत् धि आदेशः भवति। अतो हेः उतश्च प्रत्ययाद् असंयोगपूर्वात् इति सूत्राभ्याम् अदन्तादङ्गात् परस्य हेः लुक् भवति। प्रत्यय उकारः तदन्तादङ्गादपि यदि सः प्रत्ययः सः उकारः असंयोगपूर्वः अस्ति तर्हि तस्मादपि परस्य हेः लुक् भवति. So 3 possibilities here, either he or dhi or luk. Tam ta तस्थस्थमिपाम् इति आदेशः। मेः निः मिप् प्रत्ययस्य नि इति आदेशः। वस्मसोः सकारस्य नित्यङितः इति लोपः। अपि च आडुत्तमस्य पिच्च इत्यनेन उत्तमपुरुषे आट् आगमः भवति। सो आनि आव आम। इतोपि एकं सूत्रम् अस्ति, तुह्योस्तातङ् आशिष्यन्यतरस्याम्। तु हि एतयोः स्थाने आशीरर्थे यत्र प्रयोगः तत्र तातङ् इति आदेशः विकल्पेन भवति। एतावन्ति सूत्राणि परस्मैपदप्रत्ययेषु उपयुज्यन्ते। आत्मनेपदप्रत्ययान् पश्यामः चेत् तत्र झोन्तः आत्मनेपदेषु अनतः। अत्रापि अन्त अत इति अन्तादेशः अथवा अत् अत इति आदेशः। तित आत्मनेपदानां टेरे इत्यनेन सर्वेषु प्रत्ययेषु टेः एत्वं भवति। सो ते आते अन्ते अथवा अते आथे द्वे ए वहे महे इति भवति। थासः से आदेशः। अङ्गम् अदन्तम् अस्ति चेत् आताम् आथाम् इत्यत्र आकारस्य इ आदेशः लोपो व्योर्वलि इत्यनेन लोपे इते इथे इत्यस्ति। तत्र इदानीम् आम् एतः एकारस्य आम् आदेशः भवति। अतः ते इत्यस्य ताम्, आते इते इत्यत्र आताम् इताम्, अन्ते अते इत्यत्र अन्ताम् अताम्, आथे इथे इत्यत्र आथाम् इथाम् इति भवति। समाभ्यां परस्य एकारस्य व अम् एतौ आदेशौ। सो से इत्यस्य स्व, द्वे इत्यस्य ध्वम्। सो ए वहे महे
तत्र एत ऐ इत्यनेन एकारस्य ऐकारः सो ऐ वहै महै ततश्च आडुत्तमस्य पिच्च इत्यनेन आडागमे आ ऐ आटश्च इति वृद्धौ पुनः ऐ आवहै आमहै इत्येवम् आत्मनेपदप्रत्ययाः भवन्ति. सो तत्र अदन्तेषु अङ्गेषु हेः लुक् भवति एते पित् प्रत्ययाः. सो दिस् इस् वेरि वेरि इम्पार्टेण्ट् फार् द अङ्गकार्य. प्रत्ययः पित् अस्ति चेत् तन्निमित्तस्य अङ्गस्य गुणः भवितुम् अर्हति. यदि अङ्गम् इगन्तं लघुपदं वा अस्ति तदा गुणः भवितुम् अर्हति. सर्वत्र उत्तमपुरुषप्रत्ययाः पितः. ति प्रत्ययः पित्. तातङ् इति प्रत्ययस्य स्वयं ङित्वात् पित्वं नास्ति. हेः सेः हि अपित् इति विशिष्य अपित्वविधानात् पित्वं नास्ति. अतः तेषु गुणः न भवति. सो हेः अङ्गम् अदन्तम् अस्ति चेत् लुक् भवति. अनदन्तम् अङ्गम् अस्ति चेत् हि धी अथवा लुक् भवति. अभ्यस्तम् अस्ति चेत् हि अथवा धी. इदानीम् अत्र अङ्गकार्याणि द्रष्टव्यानि. केऽपि प्रश्नाः सन्ति वा? एनी क्वेश्चन्स् फ्रम् प्रीवियस् क्लासेस्? From the previous class specifically. Yes, Priya Bhagini. Tatang, how does that become tat? Nakarasya halantyam ityanena itsamya. Akarah uchcharanarthah. Thank you. अन्ये केऽपि प्रश्नाः नास्ति? तर्हि गच्छामः. प्रथमः गणः ममता भगिनी. ममता भगिनी किल प्रथमगणस्य? प्रथमगणस्य भूसत्तायाम् इति धातोः लोट् लकार अदन्तमङ्गम् भू लोट् लोट् च शिशिलिङ्ग् लोटौ इत्यनेन लोट् आदेशः. लोट् लकारः हलन्त्यम् इत्यनेन टकारस्य इत्संज्ञा तस्य लोपः. ओम् इत्यस्य उपदेशे अजनुनासिक इति इत्यतः अन्त्य अनुनासिक अच् वर्णस्य लोपः तस्य लोपः सूत्रेण. अनन्तरं लस्य अधिकारे तिप्तस्ति सिप्तस्तां विप्पस्मस्तातां झथातासां ध्वम् इत् वहि महि सूत्रेण प्रथमपुरुष एकवचने तिप् प्रत्ययः. भू तिप् इति रूपं. तदनन्तरं तिङ्क्षित् सार्वधातुकम् इत्यनेन सार्वधातुकसंज्ञा. कर्तरि शप् इति शप् प्रत्ययः. लशक्वतद्धिते शकारस्य लशक्वतद्धिते इत्यनेन लोपः. पकारस्य हलन्त्यं लशक्वतद्धिते इत्यनेन इत्संज्ञा तस्य लोपः. पकारस्य हलन्त्यम् इत्यनेन इत्संज्ञा तस्य लोपः. भू आ तिप् इति स्थिते येरुः इत्यनेन इकारस्य उकारः. आदौ गणकार्यं भू अ तत्र किं भवति? भू अत्र सार्वधातुक अर्धधातुकयोः इत्यनेन गुणः भो इति रूपम्. यचो यवा यावः इत्यनेन ओकारस्य औकारः भव अ तु इति भव. सो एतावत् पर्यन्तं सर्वेषु प्रत्ययेषु समानं. So this is common for all. So we have the anga, bhava and the pratyaya. इदानीम् अग्रे केवलं प्रत्ययस्य किं भवति? ति प्रत्ययः. ति प्रत्ययः येरुः सूत्रेण इकारस्य उकारः. तुह्योस्ताङ्ग शिष्यन्यतरस्याम् अनेन तातङ्ग इत्यपि प्रत्ययः. भव तु भव तातङ् इति तातङ् इत्यत्र
अकारस्य उपदेश संज्ञा अकारः उच्चारणात् सो तात् इत्येव सो भव तु भव भव तात् अङ्गकार्यं किमपि नास्ति आम् भव तु भव तात् रूपाणि सिद्ध्यति एचोयवायवः पूर्वमेव उक्तं तावदेव अग्रे द्विवचनप्रत्ययः भव इति अङ्गं द्विवचनस्य प्रत्ययः तस् इति तत् न विभक्तौ तु स्मः इत्यनेन सकारस्य इत्संज्ञा भवितुं न अर्हति तस्थस्थमिपां तातं तामः अनेन तां तं तामः अनेन तां प्रत्ययस्य तस् प्रत्ययस्य ताम् इति आदेशः भव ताम् इति रूपम् भवन्तु बहुवचनम् अत्र झि इति प्रत्ययः भव अङ्गः झोन्तः इत्यनेन झकारस्य अन्त् आदेशः भव अन्ति येरुः अनेन इकारस्य उकारः भवन्तु अन्तु भव अन्तु अतो गुणे इति न दीर्घः भव अन्तु अतो दीर्घो अतो गुणे इत्यनेन भव अन्तु एतौ सवर्णदीर्घसन्धिः न भवति किन्तु अतो गुणे इत्यनेन सवर्णदीर्घः न भवति इति नोच्यते किमुच्यते किं भवति गुणनिषेधः भवति तर्हि भव अन्तु इत्येव रूपं भवति भवन्तु इति कथं भवति भव अन्तु उभयोः अकारयोः पररूपम् एकादेशः भवति अतो गुणे अपदान्तादकारात् गुणे परतः पररूपम् एकादेशः सो एतयोः स्थाने सवर्णदीर्घं बाधित्वा ह्रस्व अकारः आदेशः अनेन भवति अतः भवन्तु केवलं सवर्णदीर्घनिषेधः क्रियते चेत् अग्रे किं करणीयं किं भवति इति चेत् केवलं भव अन्तु इति पृथक् पृथक् एव भवति तत्र उभयोः अकारयोः स्थाने पररूपं नाम ह्रस्व अकारः एकादेशः क्रियते सो भव अन्तु भवन्तु पररूपं भवन्तु इति रूपं तत्र अष्टाध्यायी.com मध्ये नश्चपदान्तस्य झलि अनुस्वारस्य इ परसवर्णः दृष्टं तदेव यत्र यत्र अन्तु अन्ति अथवा अन्तु तत्र सर्वत्र भवति लेखनीयमिति नास्ति that is the difference between a computer generated prakriya and a human prakriya okay vayam tatra vastutah tatra bahutra kevalam tatra iti na bahutra bahunam sutranam if you program a sutra it will apply everywhere okay yada vayam pathamah yatra apekshitam tattu tatra asti iti janimah sarvatra lekhaniyam iti tu nasti etad vishishya this particular आदेश नश्चापदान्तस्य झलि and but it is required तत्र अस्ति इति सत्यं अग्रे उत्तमपुरुष एकवचनं भव मध्यमपुरुष एकवचनं भव अङ्गस्य सिप् प्रत्ययः अत्र सि इति शिष्यते हलन्त्यं तस्य लोपः इत्यनेन सेर्ह्यपिच्च सूत्रेण सकारस्य हकारः भव हि सि इत्यस्य हि आदेशः सेः हि सी is fully replaced by he तुह्योस्तातङ्शिष्यान्यतरस्याम् इत्यनेन आशिष्यन्यतरस्याम् इत्यनेन तातङ् इत्यपि प्रत्ययः भव हि भव तात् रूपाणि भव हि अत्र अतो हेः इत्यनेन हिकारस्य लोपः भव इति
रूपं भवतात् अत्र भवतात् इति संयोगे भवतात् इति रूपम् द्विवचनं भव थस् इति प्रत्ययः लोटो लङ्वत् इत्यनेन थस् प्रत्ययस्य तम् इत्यादेशः तस्थस्तमिपां तातं तामः सूत्रेण सूत्रद्वयमपि लेखनीयं लोटो लङ्वत् तस्थस्थमिपां तां तं तामः भवत्तम् इत्यनेन रूपं बहुवचनं भू थ इति प्रत्ययः अत्रापि लोटो लङ्वत् अनेन थकारस्य तकारादेशः तस्थस्तमिपां तां तं तामः सूत्रेण भवता भवता इति रूपम् उत्तमपुरुष एकवचनं तत्र भव मिप् इति प्रत्ययः लोटो लङ्वत् अत्रापि मेर्निः सूत्रेण मकार लोटो लङ्वत् इति अत्र नापेक्ष्यते मेर्निः इत्यनेन मकारस्य नि आदेशः नि इत्यस्य नि आदेशः भव नि भव नि भव अत्र भव नि इति रूपम् आडुत्तमस्य पिच्च आडुत्तमस्य पिच्च इत्यनेन प्रत्ययस्य आट् आगमः प्रत्ययस्य आट् आगमः टकारस्य लोपः भव आनि अकसवर्णे दीर्घः भवानि अकसवर्णे दीर्घः भवानि भवानि द्विवचनं वस् इति प्रत्ययः भव वस् अत्र लोटो लङ्वत् इत्यनेन नित्यं ञितः इति भव नित्यं ञितः इत्यनेन सकारस्य लोपः तत्र न विभक्तौ तु स्मः इत्यनेन सकारस्य संज्ञा न भवति नित्यं ञितः इत्यनेन अन्त्यसकारस्य लोपः भव वा आडुत्तमस्य पिच्च इत्यनेन आट् आगमः भव आव अकसवर्णे दीर्घः भवाव बहुवचनं मस् इति प्रत्ययः भव मस् लोटो लङ् इत्यनेन नित्यं ञितः सकारस्य लोपः भव म आडुत्तमस्य पिच्च आट् आगमः भवाम अकसवर्णे दीर्घः भवाम सम्यक् धन्यवादः भगिनी सो भव तु भवतात् भवतां भव अन्तु इत्यत्र अतोगुणे इति पररूपे भवन्तु भव अतो हेः इति हेर्लुक् भवतात् भवतं भवत भवानी भवाव भवाम इत्यत्र अकसवर्णे दीर्घः इत्यनेन सवर्णदीर्घः सो एधः इत्यस्ति बट् नेक्स्ट् षष्ठगणस्य दर्शनवेलायाम् आत्मनेपदं पश्यामः उषा भगिनी किल षष्ठगणस्य परस्मैपदं तु समानं भवति आत्मनेपदं भगिनी आत्मनेपदस्य एतद् वदतु तुद इत्यत्र दकारोत्तराकारस्य उपदेशे अजनुनासिक इत् तस्य लोपः तुद् इति शिष्यते तुद् फार्मुला रूपेण उक्त्वा गच्छामि वा चिन्ता ल इति शिष्यते सूत्रं लोट् च तुद् इति प्रत्ययः लस्य इति अधिकारः तिप्तस्जि सिप्तस्तं विप्वस्मस्ताथां च था साथं ध्वम् इट्वहि महिङ् इत्यनेन तुदादिभ्यः शः इत्यनेन श विकरणः तुद् श तत्र आकारः शिष्यते
तुद् अ त भवति अत्र टित आत्मनेपदानां टेरे इत्यनेन तुद् अ त तकारोत्तर अकारस्य एकारः भवति पुनः तस्य एकारस्य आमेतः इत्यनेन आम् इति आदेशः भवति तुद् अ ताम् तुदताम् इति भवति तुदताम् नेक्स्ट् तुदेताम् इति तुद् लोट् लोट् च इत्यनेन लोट् तत्र सर्वत्र तद् भवत्येव लोट् विकरणः सो तुद इति अदन्तम् अङ्गम् सो तुद आताम् तुद आताम् तुदादिभ्यः आतोङ् इतः इत्यनेन आताम् इत्यत्र आकारस्य इय आदेशः भवति लोटो लङ्वत् इति स्वीकृत्य कुर्मः चेत् लोटो लङ्वत् नापेक्षितं तत्र न सार्वधातुकम् अपित् इति स्वीकृत्य करणीयम् आतोङ् इतः आम् ङित्वा सार्वधातुकमपि इत्यनेन ङित्वा तातोङितः इत्यनेन इ आदेशः तत्र इय इत्यत्र यकारस्य लोपो व्योर्वलि इत्यनेन यकारस्य लोपः भवति अकार इकारयोः गुणः भवति एकारः आद्गुणः इत्यनेन तुद् ए ताम् भवति तुद् ए त आता आम् इत्यस्य एकारः भवति टित आत्मनेपदानां टेरे एकारस्य आम् आदेशः भवति आमेतः इत्यनेन तुद ए ताम् तुदेताम् इति भवति सम्यक् किन्तु क्रमः सर्वदा इत्युक्ते आदौ आताम् इति स्थिते टित आत्मनेपदानां टेरे इत्यनेन एत्वं ततः आमेतः तत्तु सर्वत्र भवति अतः आदौ तत् कृत्वा अनन्तरम् आतोङितः इत्यनेन इयादेशः लोपो व्योर्वलि इतां तुद इताम् अन्ते सन्धिकार्यं सर्वदा अङ्गकार्यं समाप्य अन्ते सन्धिकार्यम् अतः अन्ते आद्गुणः तुद इतां तुदेताम् भगिनि अस्तु झोन्तः इत्यनेन अन्तादेशः भवति तदनन्तरं तुद अन्त अकारस्य टित आत्मनेपदानां टेरे इत्यनेन एकारः आमेतः इत्यनेन एकारस्य आम् आदेशः तुद अन्त आम् इति स्थिते अतो गुणे इति पररूपं तुद अन्त आम् तुदन्ताम् अतो गुणे इति अन्ते करणीयं वा पूर्वं अन्ते एव तदपि सन्धिकार्यमेव तुद अन्तां तुलन्ताम् तुदस्व तत्र थास् प्रत्ययः तुद थास् तत्र थाससे इत्यनेन से इति आदेशः तुद सकारोत्तर एकारस्य सवाभ्यां वामौ इत्यनेन व आदेशः भवति तुदस्व तावदेव किल भगिनि तत्र आमां तावदेव नित्यमपि नास्ति न मम एतावदेव वा इति भ्रमः जातः तदेव एतत् सर्वं कृत्वा अनन्तरं लट्लकारं पुनः पश्यामः चेत् अयो लट्लकारे किमपि नास्ति इति भवति तुद इथाम् इथाम् इति भवति तत्र केवलं योजनम् आतोङितः इत्यनेन इयादेशः तुद पुनः अहं किञ्चित् इतस्ततः अभवत् पूर्वं यथा दोषः कृतः आमां चिन्ता नास्ति सो आथाम् इत्यस्ति चेत् आदौ टितात्मनेपदानां टेरे अनन्तरम् आमेतः अनन्तरम् आतोङितः पुनः लोपो व्योर्वलि अन्ते आद्गुणः तुदेथाम् तुदध्वम् इत्यत्र तुद ध्वम् इत्यत्र ध्व एकारः भवति टितात्मनेपदानां टेरे इत्यनेन पुनः एकारस्य सवाभ्यां वामौ इत्यनेन अमादेशः भवति तुदध्वम् तुदै
अत्र एव मम भ्रमः अभवत् भगिनि। तुद इ इति स्थिते टितात्मने पदानां टेरे इति इट् प्रत्ययस्य इ इत्यस्य एकारः भवति। तुद ऐ इति भवति एत ऐ। एतस्य अनन्तरं तुद आडुत्तमस्य पिच्च इत्यनेन ऐ इत्यस्य आडागमः भवति। अतः तुद आ ऐ इति भवति। तुद आकार ऐकारयोः आटश्च इत्यनेन वृद्धिः। पुनः तुद ऐ इति द्वयोः वृद्धिरेचि इत्यनेन वृद्धिः तुदै। सम्यक् सम्यक्। तुदावहै अत्रापि तुद वहि इति प्रत्ययः। वहि इत्यत्र हकारोत्तर इकारस्य एकारः भवति टित आत्मने पदानां टेरे इत्यनेन। तुद वह वह ऐ इति भवति एत ऐ। आडुत्तमस्य पिच्च तुद आ वह ऐ। तुद तुद अत्र अकार आकारयोः आकारः भवति अकस्सवर्णे दीर्घः इत्यनेन तुदावहै इति भवति। तुदामहै। तुद मह हकारोत्तर इकारस्य टित आत्मने पदानां टेरे इत्यनेन एकारः। एकारस्य एत ऐ इत्यनेन ऐकारः। तुद महै इति भवति। मध्ये आडुत्तमस्य पिच्च इत्यनेन आडागमः भवति। तुद अकार आकारयोः अकस्सवर्णे दीर्घः इति दीर्घः तुदामहै इति भवति। सम्यक्। सो अत्र प्रत्यय परिवर्तनं गतवर्गे अधीतं। सो अङ्गकार्यं योजने किमपि नूतनं नास्ति किल, पूर्वं यथा दृष्टं। सो अन्तु अन्ताम् इत्यत्र अतोगुणे इति पररूपं। सो भवन्तु तुदन्तु नुदन्तु एध अन्ताम् एधन्तां तुदन्तां नुदन्ताम् इति। अन्येषामपि अदन्ताङ्गानां समानम्। इकारः अस्ति चेत् आद्गुणः इत्यनेन गुणः। एतद्वयं नूतनं बिकास् वी डिडंट हैव सो फार। पूर्वतन लङ्लकारे वा लट्लकारे वा अस्य प्रसक्तिः नासीत्। आकारः यत्र अस्ति तत्र अकस्सवर्णे दीर्घः इत्यनेन सवर्णदीर्घः भवति। सो भव आनि भवानि भव आव भवाव भव आम भवाम। अत्र किञ्चित् अवधानं दातव्यं। कदाचित् किं भवति, भवनि अथवा भवव इत्यस्ति चेत् तत्र संस्कारबलात् अतो दीर्घो ययि इत्यनेन दीर्घे कृते अस्तु भवाव इति कर्तुं शक्यते। भ्रमः तथा भवति। If you are thinking of lat lakara, so in lat lakara you have bhava vas. So we directly do ato dirgho yayi and bhavavas bhavavaha. A tendency is to do the same here. Just do nityang itaha bhavava and do ato dirgho yayi and do bhavava, which is not correct. Itohi atra aduttamasya piccha ityanena adagamah bhavati. Adagame krute अतो दीर्घो ययि इत्यस्य प्रसक्तिः नास्ति, ययादित्वं नास्ति। सो भव आव इति कृत्वा अकस्सवर्णे दीर्घः इत्यनेन दीर्घे भवाव इति भवति। सो दो भवावः and भवाव look similar with just the lope of the sakara. The prakriya is different. स्मर्तव्यम्। एवमेव अत्र वृद्धिद्वयं भवति। ऐ एकारः अस्ति तत्र आदौ एत ऐ इत्यनेन ऐकारः, ततः आडागमः आटश्च इति वृद्धौ प्रत्ययः ऐ एध ऐ, ततः वृद्धिरेचि इत्यनेन वृद्धौ एधै इति भवति। सो देयर विल बी टू कॉन्सिक्यूटिव वृद्धिस् देयर, वन by आटश्च फॉलोड by वृद्धिरेचि। तत्र अवधानं दातव्यम्। अग्रे गच्छामः। तृतीयगणः Rama Bhagini. So from now on we will leave the pratyaya, we will take the pratyaya as we will assume we know the pratyaya nirmanam. Angakaryam kim bhavati ityeva pashyamah samayanurodhena. Can I share my screen?
Oh, sure. Yes, please. Can you see the Baraha pad? Not yet. Have you Oh, shared? I have to say share, yeah. You can see it, no? Yeah. So you want me to skip the first few steps, right? Yeah. Only the end. What happens in the last part? Because we've done this. Juhotu. Mm. प्रथमपुरुषे एकवचनं तिप् प्रत्ययः. Up to juhu anyway we already know. And Correct. then juhu tu. Yeruhu कारणेन एरु सूत्रकारणेन ति तु भवति जुहुतु भवति जुहुतात् विकल्पेन तुह्योस्तातङ्गा शिष्यन्यतरस्यां कारणेन जुहुतात् अपि भवति आशिषि in the sense of आशीर्वाद आशिषि. How do you say that? आशिषि. आशिषे अर्थे आशिषे अर्थे आदेशः. तात् आदेशः भवति. तातङ् अस्ति अतः निद्वद् भवति. अतः सार्वधातुक अर्धधातुकयोः कारणात् गुणः न भवति जुहुतात् एव भवति. परन्तु जुहुतु सार्वधातुक अर्धधातुकयोः कारणात् जुहोतु भवति. सम्यक्. सो अत्र स्मर्तव्यं जुहोतु जुहुतात् तु तिप् प्रत्ययः पित् अतः इगन्तस्य अङ्गस्य गुणः भवति. तातङ् आदेशः तु ङित् अस्ति. ङित्वात् तत्र ङिति च इति गुणनिषेधः भवति. सो जुहोतु जुहुतात्. प्रथमपुरुष द्विवचन तस् प्रत्ययः जुहुताम्. जुहु तस् प्रत्यययोजनेन लोटोलङ्घ्वत् ऐ मिस्ड अ स्टेप्. लोटोलङ्घ्वत् कारणात् तस् प्रत्यय ताम् आदेशः भवति. तस्तमिपां तान्तं तामः कारणात् अतः जुहुतां भवति. जुहुताम्. सो अयमपि अपित् प्रत्ययः अतः गुणः न भवति. सो जुहोतु जुहुतात् जुहुताम्. जुह्वतु प्रथमपुरुष बहुवचने झि प्रत्यय कारणेन जुहु झि जुन्तः कारणात् नो झोन्तः adabhyastat. Instead of jhontah it will be ati and then it will become atu. Oh, I made that mistake. Okay, ati and then atu directly. No, no. Oh, okay. So ati bhavati adabhyastat karanat atu bhavati. Juhvatu hashnuva sarvadhatuke karanat especially for who dhatu, that sutra will apply here, and therefore it will become juhvatu. Is it right? Yan, correct. So the sutra is hushnu voho sarvadhatuke. Hushnu. Yanadeshah bhavati. Juhudhi juhutat. Madhyama purusha ekavachane sit pratyayah. Here सी प्रत्यये सेव्ह्य पिच्च इति सूत्रेण हि आदेशः भवति. जुहु हि विकल्पेन जुहुतात् भवति. तुह्योस्तातङ्गा शिष्यन्तरस्यां कारणात् जुहुधि जुहुतात् पूजल्भ्योर् हेदिः कारणात् हि स्थाने धी भवति. जुहुतात् stays like that, no change. Right. So both he and tat are not allowing guna. He because the sutra says ser hi apiccha and tatang because it is nit. So ubhayatrapi gunaha na bhavati. Juhudhi juhutat.
I think I missed that step everywhere. First time I wrote, but everywhere you have to write no, that it is not apit. needing. The Guna No? Nisheda you don't need to write, but you have to remember, that's all. Okay. Okay. Then juhutam, madhyama purusha divachane thas pratyaya. Thas pratyayasya loto langvat tastam tamipam tantantamah karanat thas प्रत्यये तम् आदेशः भवति जुहु तम् गुणादेशः न भवति इदानीम् अत्रापि जुहुत मध्यमपुरुष बहुवचने थ प्रत्यय अत्रापि लोटो लङ्घ्वत् तस्तत् समीपां तान्तन्तामः कारणात् जुहुत भवति जुहुत त आदेशः भवति देन् जुहवानि उत्तमपुरुष एकवचने निप् प्रत्यय नि स्थाने निर्निः सूत्रात् नि आदेशः भवति नि आडुत्तमस्य पिच्च कारणात् आनि भवति अडागमः भवति सार्वधातुकार्धधातुकयो कारणात् गुण भवति जुहो भवति जुहो आनि जुहो आनि येचोयवायः कारणेन आव आगच्छति जुह्वानि फाइनल आदेशः जुह् अव् वकारान्तः अव इति नास्ति अयवायाः इत्यनेन अव् जुहव आनि जुहवानि ओके जुहवाव उत्तमपुरुष द्विवचने वस् प्रत्यय स्थाने फर्स्ट ऑफ ऑल वस् नित्यङ्गितः बिफोर् नित्यङ्गितः लोटो लङ्घ्वत् नित्यङ्गितः कारणेन वस् स्थाने व आगच्छति आडुत्तमस्य पुच्च अडागमः जुहु आव then again same thing जुहो आव then एचोयवायवः कारणेन जुह् आव् आव अतः जुहवाव आगच्छति जुहवाव. So all three uttama purushas gunaha, that is the only purpose or one of the most important purpose of ad uttamasya pit cha. Pit pitvat gunaha bhavati. So juhavani juhavava juhavama अन्यत्र तु जुहु जुहोतु जुहुतात् जुहुताम् उकारः श्रूयते अत्र तु अकारः जुहवाव जुहवाम. Same thing for juhavama also. Yes. So samyak. So there is also the bhi. You want me to show the bhi also? I have done that. No, it's okay. I think it is the same. So it is the same guna. The only difference is, the only addition is there will be two forms in very important one, that is haladi bhiyo anyatarasyam, right? So which is that is actually the the tam dvivachana also in even in bibhitat. So the first pratyaya only you will have madhyama purusha ekavachana sit pratyaya, correct? Bibhihi bibhihi bibhitat bibhitat. The reason that happens is because say here picture will give me bibhihi and biyonyatarashyam will give bibhihi. And similarly, even with tuhyostatang shishyantarasyam, you will get bibhitat and bibhitat because of this operation. biyonyatarashyam yatra yatra haladi apit sarvadhatukam. Haladi sarvadhatuka which is not pit, so everywhere we will get it. Dhanyavadaha. So we'll come back to this.
So atra kim bhavati pitsu pratyayeshu juhu bibhi ubhayamapi igantam angam. So you will have sarvadhatuka ardhadhatukayoho. So juhotu bibhetu gunaha एवमेव उत्तमपुरुषे गुणः सार्वधातुकार्धधातुकयोः followed by एचोयवायावः. So जुहवानि जुहवाव जुहवाम बिभयानि. So ekara and here it is ayadesha. बिभयानि बिभयाव बिभयाम. अतु अजादि अपित् सार्वधातुके जुहु इत्यस्य हुष्णुवो सार्वधातुके इति यण् बिभि इत्यस्य एरनेकाचो संयोगपूर्वस्य इति यण्. So जुह्वतु बिभ्यतु. And bhi dhatohu, wherever it is haladi apit sarvadhatuka bhiyo anyatarasyam iti vikalpena ikaradeshah bhavati. So bibhitat bibhitat, bibhitam bibhitam, bibhihi bibhihi, bibhitam bibhitam, bibhita bibhita. Sarvatrapi rupadvayam bhavati. So ahatya madhyama purusha ekavachane chatvari rupani. Bibhihi bibhihi bibhitat bibhitat iti. Agre gacchamaha panchamaganaha. प्रिया भगिनी. पंचमगणः सुनु इति अङ्गम्. From there, if I start, it's enough, or right from the beginning. Yes. No, Sunu iti. Sunu. Only the anga class, yes. Sunu tip pratyayah. Tip ityeva bhavattu. That's okay. We know the pratyayah bhavantu. Okay. Sunu tu सार्वधातुक अर्धधातुकयोः इत्यनेन सुनो तु रूपम्. And then सुनु तु तुह्योस् तातङ् आशिषि अन्यतरस्याम् इति सूत्रेण तातङ् इति आदेशः भवति. सुनुतात् इत्यपि रूपम्. सुनोतु सुनुतात्. Then next sunu tas sunutam. Tas tas tam ipam tam tam tamaha. Tadeva rupam sunutam. Then next is sunu g, that becomes sunu antu. And then husnuvoho sarvadhatuke iti sutrena यण् आदेशः सुन्वन्तु इति भवति. सम्यक्. नेक्स्ट सुनु सी सेर्ह्य पिच्च इति सुनु हि. and then utश्च प्रत्ययात् असंयोगपूर्वात् इति सूत्रेण लोपः भवति. सुनु इति रूपम्. Then next is sunu tas tam sunutam. Tadeva antimam rupam sunutam. Then next is sunu tha. Tas tas tha mipam tam tam tamaha sunu tha. That's all. Sunu tha. And then sunu mip mer nihi ityanena sunu ni. And then aduttamasya picha sunu ani. And then sarvadhatuka ardhadhatukayoho iti sutrena suno ani. And then echo ayavayavaha iti sutrena sunavani. Samyak. Next is sunu vas sunu va, then sunu ava. Sarvadhatuka ardhadhatukayoho iti sutrena suno ava. And then echo ayavayavaha sunavava. Next sunu mas nityam gitaha aduttamasya picha sunu ama. Then sarvadhatuka ardhadhatukayoho iti sutrena suno ama. Echo ayavayavaha sunavava. Samyak. आत्मनेपद रूपाणि अपि वदामि. प्रत्ययं स्वीकृत्य केवलम् अङ्गकार्यं. सो सुनु ताम्. सुनु ताम्. आमेतः इति सूत्रेण सुनुताम्. देन् सुनुताम् तदेव रूपम्. नेक्स्ट् इस् सुनु आताम्. हुस्नुवोः सार्वधातुके इति सूत्रेण सुन्वाताम्.
And next for sunu ja, it is sunu atam, ametah sunu atam. And then hushnuvoho sarvadhatuke iti sutrena sunvatam. And then next is sunu tas. After tasas say, it is savabhyam mamau sunu sva. Adesha pratyayo iti sutrena sunushva. Sakarasya shakaradishaha bhavati. And then next sunu atham. Sunu atham. Hushnuvoho sarvadhatuke iti sutrena sunvatham. Next sunu dvam. It is just sunudvam. Savapyam vamau iti dvam finally, and then sunudvam. Samyoge sunudvam. Next sunu it. Sunu ai. Sarvadhatuka ardhadhatukayoho ityanena suno ai. Echo ayavayavaha iti sutrena sunavai. Next sunu vahi. Sunu a vahai. Sarvadhatuka ardhadhatukayoho iti sutrena suno a vahai. Then echo ayavayavaha iti sutrena sunava vahai. Next sunu mahing. Sunu a mahai. Sarvadhatuka ardhadhatukayoho iti sutrena suno a mahai. And then echo ayavayavaha iti sutrena sunava mahai. Samyak. Uttamam. So there is nothing in this gana, only two karyas. Pitsu pratyayeshu gunaha yadi ajadi pratyayah asti avadeshaha. So sunavani, sunavava, sunavama, sunavai, sunavavahai, sunavamahai. Apitsu ajadi pratyayah asti chet hushnumoho sarvadhatuke ityanena yan. So yanadeshaha bhavati. Sunvantu, sunvatam, sunvatam, sunvatham. Nothing else. Sunu sva adesha pratyayoho ityanena shatve sunushva. So ashtama ganaha Sri Vidya Bhagini. Hello, am I audible, ma'am? Yeah. Hello. Yes, I can hear you. Am I audible? Yeah. Okay. Yes. Yeah. Tanu, Angam is Tanu here. Tanu tape. Yeruhu idi Tanu tu. Tanu tu. Sarvadhatuka arthadhatuka yeho idi Tanu tu. Tuhyoho tatal ashishi anyatarasyam idi. Tat adesha bhavati. Here guna doesn't happen, so it is tanutat. So two rupam, tanotu and tanatu. Tanutat. In tanu plus tam, tanu plus tas samipam tam tam tamaha idi tanutam. Tanu plus ni, jo antaha idi. After applying jo antaha yeruhu, we get tanu plus antu. Iko enache idi tanvantu. Samyak. Tanu sipratyaye sehi apiccha idi tanuhi. Applying udasya pratyayat asangyogat purvat idi sutrena. Ki lopaha, we get one rupam tanu. And applying sutra, dukyoho tatang ashishi anyatarasyam iti. Tat adesha bhavati tanutat. So we get the rupam tanu and tanutat. Tanu plus tam. We get tanutam and tanuta. For Uttama Purusha, it is Tanu Mip. Mernihi idi ni. At Uttamasya idi Ani. Tanu Ani. And applying Sarvadhatuka Ardhadhatuka yogo, we get Tanu Ani. Yesho Ayavayavaha idi Tanavani. Tanu Vas.
नित्यं नितः on applying नित्यं नितः we get tanu at uttamasya इति भाव तान् on applying सार्वधातुक आर्धधातुक योगो इति तनु आव एचो अयवायवः इति तनवाव. Similarly we get tanu mas, we get tanamama. For atmani padam tanu तित आत्मने पदानां तेरे इति तनु ते आम् एतः इति तनुतां तनुताम् तनु आताम् on applying तित आत्मने पदानां तेरे आम् एतः इति आताम् इको एनचि इति तन्वाताम् तनु ज आत्मनेपदेषु अनतः इति अत स्थित आत्मनापदम् आत्मनेपदानां तेरे इति अते आम् एतः इति तनु अताम् इको एनचि इति तन्वताम्. सम्यक्. तनु तास् तासः से इति तनुसे सवाभ्यां वामो इति तनुस्व. On applying आदेश प्रत्ययोः इति तनुष्व. तनु आतां तनु on applying चित्त आत्मनेपदानां तेरे इति तनु आते आम् एतः इति तनु आताम् इको एनचि इति तन्वाताम्. तनु त्वं चित्त आत्मनेपदानां तेरे इति द्वे सवाभ्यां वामो इति द्वम् तनु द्वम् तनु इ स्थित आत्मनेपदानां तेरे इति ये एते ये इति एत इति ऐ आट् उत्तमस्य इति आ ये सार्वधातुक आर्धधातुकयोगो इति गुणः भवति तनु आ ये आटस्य इति वृत्तिः तनु ऐ तनवै एचो इति तनु तनवै. सम्यक्. तनुवहि तित आत्मनेपदानां तेरे इति तनुवहे एत ऐ इति वहै तनु आट् उत्तमस्य इति तनु आवहै सार्वधातुक आर्धधातुकः इति गुणः भवति तनु आवहै एचो अयवायवः इति तनवावहै. Similarly we get for तनुमहि तनवामहै. सम्यक्. उत्तमम्. Okay. So अत्रापि very similar to the fifth gana pitsu pratyayeshu gunaha shakyate chet avadeshah. So tanotu tanavani tanavava tanavama tanavai tanavavahai tanavamahai. अजादि अपित् प्रत्ययः अस्ति चेत् अत्र इको एणचि हुष्णुमोः सार्वधातुके इति न भवति श्नु नास्ति केवलम् उ प्रत्ययः अतः इको एणचि इत्यनेन एणादेशे तन्वन्तु तन्वातां तन्वतां तन्वाथाम् इति रूपं भवति. Okay, so we will stop here. So there are 3 more ganas I think. So the 9th gana and then the 2nd and the 7th ganas which we will take in the next class. So atra asya ashayah ayameva. So even if we go slow, if you are comfortable with each lakara as we move ahead, ante punaha pathaniyam iti nasti. Vastutah tinganta prakriyayam yatha yatha adhyayanam kriyate tatha abhyasah kriyate chet alam. So by the time we reached the end, you should be comfortable with the earlier lakaras. Atayeva punah punaha sutranam uchcharanam shravanam तेन स्मरणं भवतु इत्येव आशयः. प्रश्नाः सन्ति चेत् पृच्छन्तु. अग्रिमवर्गे इतोपि गणत्रयं कुर्मः. Any questions? I think some. Yeah. क्षम्यतां भगिनी, उषा अत्र तद् दलकृत्य विषये अद्य समयः भवति चेत् वक्तुं शक्नोति वा इति वदामि. अन्ये केऽपि प्रश्नाः सन्ति वा? एनिथिङ्ग् रिलेटेड् टु द अन्तःप्रक्रिया नास्ति? अस्तु. भगिन्या दलकृत्यस्य विषये विशिष्य तत्र किं सूत्रं? न पदान्ताट्टोरणां किल? किञ्चित् पृष्टं वदामि,
ये इच्छन्ति तिष्ठन्तु नो चेत् गन्तुमर्हन्ति. So there is a concept called dalakrityam. Vyakarane dalakrityam iti bahu mukhyam bhavati. So tatra katham bhavati iti kim dalakrityam nama kim tatra ekam udaharanam svikritya tatra katham bhavati iti pashyamah. Napadantat toranam iti sutram asti. Sutram kutra asti iti chet अत्र अष्टमाध्याये चतुर्थपादे स्तोहुश्चुनाश्चुः ष्टुनाष्टुः इति प्रसङ्गः. श्चुत्वं ष्टुत्वं च विहितं. तत्र निषेधः क्रियते न पदान्तात् टोः अनाम् इति. कः अर्थः? पदान्तात् टवर्गात् परस्य टु इत्यस्य षष्ठी विभक्तौ टोः. सो पंचमी विभक्ति. पदान्तात् टवर्गात् परस्य स्तोः इति अनुवर्तते. स्तोश्चुनाश्चुः इत्यस्य इत्यतः. सो सकार तवर्गयोः ष्टुः न. सो पदान्तात् टोः परस्य स्तोः ष्टुः न इति पूर्णं सूत्रम्. पदान्ते टवर्गः अस्ति ततः परं सकारः तवर्गः वा अस्ति चेत् ष्टुत्वं न भवति इति ष्टुत्वनिषेधः. किमर्थम् उच्यते इति चेत् तत्र स्तोहुश्चुनाश्चुः ष्टुनाष्टुः इति सूत्रद्वये अपि कः विशेषः? तृतीया विभक्तिः अस्ति. स्तोः श्चुनाश्चुः ष्टुनाष्टुः तृतीया विभक्तिः अस्ति चेत् पूर्वम् अस्ति चेदपि भवति, परत्र अस्ति चेदपि भवति. सो द सकार तवर्गयोः स्थाने श्चुत्वं भवति अथवा ष्टुत्वं. So whether it is preceded by or followed by shchu, you will have shtutva, and similarly with shtutva. तत्र किमुच्यते? पदान्तात् टवर्गात् परस्य ष्टुत्वं न भवति. उदाहरणं किमस्ति? षड् सन्तः इति उदाहरणम् अस्ति. तत्र षड् इत्यत्र षड् इति पदं पदान्ते टवर्गः डकारः अस्ति, ततः अग्रे सकारः अस्ति. सो अत्र ष्टुत्वं न भवति इति अस्य सूत्रस्य उदाहरणं, साक्षात् उदाहरणम्. एवं षड् तरन्ति इत्यस्ति चेत् अस्य तकारस्य ष्टुत्वेन टकारः न भवति. सो एतावत्तु सर्वेषु सूत्रेषु भवति. सूत्रं सूत्रार्थः तस्य उदाहरणम्. तत्र सिद्धान्तकौमुदीं पश्यामः चेत् अग्रे द्वित्र प्रश्नाः सन्ति. सो इयं तु काशिका. अत्र पदान्तात् किम् ईटे, टोः किं सर्पिष्टमम्. So this portion is what we call as dalakrityam. Dalakrityam, dalam is pieces or petals, right? So dalakrityam ityasya arthaha to break a sutra into pieces and to see what happens if you remove one part of a sutra. Ekaikam padam स्वीकृत्य तत् पदं नास्ति चेत् किं स्यात्? What would happen? Where are you affecting? This is like something like debugging if you are familiar with programming. So you write a code where if something is wrong, if you remove some part, what goes wrong? Okay, that is exactly what we do in dalakritya. Yatra dalakrityam kriyate tatra सूत्रे किमपि पदं नास्ति चेत् किं भवति इति प्रश्नः. So the standard construction of doing dalakritya is this: पदान्तात् किम्. So पदान्तात् किम् इत्युक्ते कः अर्थः? यदि सूत्रे पदान्तात् इति पदं नास्ति तदा किं भवति? What would be the problem if this sutra did not contain padantat? If the sutra were just na toranam, टवर्गात् परस्य स्तोः ष्टुत्वं न भवति, तावदेव वदामः चेत् कः क्लेशः इति प्रश्नः. प्रश्नस्य आशयः कः? पदान्तात् किम्. This is a standard structure in all व्याकरण text. अत्र पश्यन्ति चेत् काशिकावृत्तौ अपि अस्ति पदान्तात् इति किम्. There will be an answer to that given right there. The answer, there will be usually no explanation, just a word. He will give you one example word which would go wrong if you remove padantat. Ite ityasti. Ite ityukte kaha arthaha iti chet. Nileshah likitavan va? Na likitavan. Okay. So id te
सो ईड इति धातुः अस्ति, ईडस्तुतौ इति धातुः, गणाधीशमीशान सूनुं तमीडे, ईडे इति आत्मनेपदे उत्तमपुरुषे बहुवचनं, तस्य प्रथमपुरुषबहुवचने ते त प्रत्ययः टितात्मनेपदानां टेरे इत्यनेन येत्वे ईड ते द्वितीयगणस्य धातुः, अतः कर्तरि शप् इति शप् भवति, अधिप्रभृतिभ्यः शपः इत्यनेन शपः लुक् भवति. सो नौ यू हैव ईड ते. इदानीं प्रश्नः, सूत्रे यदि पदान्तात् इति नास्ति, assume that the पदान्तात् is not there, न टोर् अनाम् इत्युक्ते कः अर्थः? टवर्गात् परस्य तकारस्य ष्टुत्वं न भवति इत्यर्थः स्यात्. Hypothetically, if you delete padantat from the sutra, we would have to say if there is tavarga followed by takara, there is no shtutva, which means you cannot apply shtutva here. The form would be id te, which is, or if you do kharicha, the form would end up being eat te. Eat te iti rupam syat. Kintu vastutah rupam kimasti? Eate. Eate iti katham bhavati? ईड ते इत्यत्र तकारस्य ष्टुनाष्टुः इत्यनेन ष्टुत्वं भवति. सो ष्टुत्वे कृते we get ईड ते, तकारस्य ष्टुत्वेन टकारः, ततः खरिच इत्यनेन डकारस्य चर्त्वे कृते ईटे इति रूपं सिद्ध्यति. If we delete padantat from the sutra, you cannot derive ite. This is what we call a counter example. Ite, if padantat iti sutre nasti chet, ite iti na siddhyati. Kimartham? तत्रापि टवर्गात् परस्य तकारस्य ष्टुत्व निषेधः स्यात्, तदा ष्टुत्वं न स्यात् इति. Okay. So similarly he asks tohu kim. Astu na padantat anam ityeva bhavatu. Sutre kimasti? Stoho štuna štuhu. So shtu, there are two possibilities for štutva. One is shakara and the other is tavarga. So this sutra is saying padantat tavargat parasya štutvam na bhavati. So kimartham toho iti vaktavyam. If you just say na padantad anam, so padante shakaraha asti athava tavargaha asti chet tatah parasya štutvam na bhavati iti vadamaha chet kaha doshaha iti chet sarpishtamam. So now this is the answer to toho kim. किमर्थम टोहो इति आवश्यकं? सर्पिष्टमम् इति रूपं अस्माभिः साधनीयं. सर्पिष्टमम् इति कथं सिद्ध्यति? Okay. So you have सर्पिष्. It is a सकारान्त शब्द, तत्र षत्वं भवति. सर्पिः, सर्पिषि, सर्पींषि इति. So you have सर्पिष्. Sorry for the bad handwriting, but writing with a mouse is difficult. So we have sarpish and tamam. Okay. Tadhita pratyayah atra sarpish ityasya padatvam asti, padante shakaraha asti. Shakarat parasya takarasya štutvam bhavati. Štutve krite sarpish tamam iti siddhyati. Yadi sutre toho iti nochyate. If the sutra does not specify that the nishedha is only for a tavarga, then you would also have to apply the nishedha here. Padantat shakarat parasyapi tavargasya štutvam nishidhyeta, then you cannot derive sarpishtamam. Iti etadeva dalakrityam. You are taking apart a piece of the sutra and see what effect does it have. So if we remove padantat from the sutra, you cannot derive ite, because this nishedha would also apply to pada madhya takara. It is not padanta there. So id iti dhatuhu, te iti pratyayah. So atra padantatvam nasti, because this nishedha is only for padanta. Id te ityatra štutvam bhavati. So if you remove the clause padanta, then here also we would have štutva nishedha. Similarly, if we remove toho, shakarat parasyapi tavargasya štutva nishedha syat,
यदि तथा भवति सर्पिष्टमम् इति रूपं न सिद्ध्यति. This is called Dalakritya. This is a second level of understanding a sutra, not just directly understanding what the sutra is telling. We also see where does the sutra not apply and why. So it is like seeing if you can remove anything. Was Panini right in making such a long sutra or not? Okay, but it's a very important part. Bahushu sutreshu bhavati. So many important sutras have the Dalakritya. Both Kashika and Kaumudi will give the Dalakritya. So there is something very special there. So if you are, I mean, practically if you are writing, if there is a sutra which is given for a long answer, say 10 marks, 15 marks, you are supposed to include the Dalakritya and explain the Dalakritya. Yes, Bhagini, स्पष्टं वा? सन्देहः अस्ति चेत् पृच्छतु, क्लेशः नास्ति. आं भगिनि, बहु बहु धन्यवादाः. Any questions with this part? अस्तु. येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्. मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते.